ब्रह्मलोकादूर्ध्वभागे सर्वलोकोऽस्ति यश्रुता मणिद्वीपः स एवास्ति यत्र देवी विराजते सर्वस्मादधिको यस्मात् सर्वलोकस्ततः स्मृतः पुरा परांशयैवायं कल्पितो मनसेच्छया सर्वादौ निजवासार्थं प्रकृत्या मूलभूतया कैलासादपि गोलोको वैकुण्ठादपि चोत्तमः गोलोकादपि सर्वलोकोऽधिकस्मृतः न तत्समं त्रिलोक्यां तु सुन्दरं विद्यते क्वचित् छत्रीभूतं त्रिजगतो भवसन्तापनाशकं छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सत्तम बहुयोजनविस्तीर्णो गम्भीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः मरुत्सङ्घट्टनोत्कीर्णतरङ्गशतसङ्कुलः रत्नाच्छवालुकायुक्तोज्झषशङ्खसमाकुलः वीचिसङ्घर्षसञ्जातलकरीकणशीतलः नानाध्वजसमायुक्तनानापोतगतागतैः विराजमानपरितस्थिररत्नद्रुमो महान् तदुत्तरमयो धातुर्निर्मितो गगने तलः सप्तयोजनविस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रकरणा नानायुद्धविशारदाः रक्षकानि वसन्त्यत्र मोदमानाः समन्ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैः परिवृतो देवी भक्तियुतैर्नृप दर्शनार्थं समायान्ति ये देवा जगदीशितुः तेषां गणा वसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्षघण्टास्वनसमाकुलः हयघेषाखुराघातबधिरीकृतदिङ्मुखः गणैः किलकिलारावैर्वेत्रहस्तैश्च ताडिताः सेवका देवसङ्घानां भ्राजन्ते तत्र भूमिप तस्मिन् कोलाहले राजन्नः शब्दकेनचित् क्वचित् कस्यचित् श्रूयतेऽत्यन्तनानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिताः तदुत्तरं महासारधातुर्निर्मितमण्डलः सालोवरो महानस्ति गगनस्पर्शि यच्छिरः तेजसा स्याच्छतगुणपूर्वशालादयं परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातयः सन्ति सर्वास्तासत्र सन्ति च निरन्तरं पुष्पयुताः सदा फलसमन्विताः नवपल्लवसंयुक्ता वरसौरभसङ्कुलाः पनसावकुलालोद्राः कर्णिकाराश्च सिंसुपाः देवदारुकाञ्जनारा आम्राश्चैव सुमेरवः विकुचाकिङ्गुलाश्चैला लवङ्गाः कट्फलास्तथा पाटलामुचुकुन्दाश्च फलिन्यो जगने फलाः तालास्तमालाः सालाश्च कङ्कोला नागभद्रकाः पुन्नागाः पेलवत्साल्वका वै कर्पूरशाखिनः अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमाः गणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुजीवाश्च तथा वै कनकद्रुमाः कालागुरुद्रुमाश्चैव तथा चन्दनपादपाः खर्जूरायूधिकास्तालपर्ण्यश्चैव तथेक्ष्वः क्षीरवृक्षाश्च खदिराश्चिञ्चा भल्लातकास्तथा रुचकाकुटजा वृक्षा बिल्ववृक्षास्तथैव च तुलसीनां वनान्येवं मल्लिकानां तथैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापीचतैर्युक्तान्येवं सन्ति धराधिप कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः निर्यासष्टाविनः सर्वे स्निग्धच्छायास्तरूत्तमाः नानाऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसष्टाविणीभिर्नदीभिरधिशोभिताः पारावतसुखव्रातसारिकापक्षमारुतैः हंसपक्षसमुद्भूता वातव्रातैश्चलद्रुमं सुगन्धग्राहि पवनपूरितं तद्वनोत्तमं महितं हरिणीयूथैर्धावमानैरितस्ततः
नुच्यद्बर्हि कदम्बस्य केकारा वै सुखप्रदैः नादितं तद्वनं दिव्यं मधुष्टाविसमन्ततः कांससालादुत्तरे तु ताम्रसालप्रकीर्तितः चतुरष्टसमाकार उन्नत्या सप्तयोजनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषां तरूणां पुष्पाणि काञ्चनाभानि भूमिव पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समन्ततः तद्वनं रक्षितं राजन् वसन्तेन तुनानिशं पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पभूषाभूषितश्च पुष्पासवविघूर्णितः मधुष्टिर्माधवष्टिश्च द्वे भार्ये तस्य सम्मते क्रीडतस्मेरवदने सुमस्तबककन्दुकैः अतीव रम्यं विपिनं मधुष्टाविसमन्ततः दशयोजनपर्यन्तं कुसुमामोदवायुना परीतं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनम् ताम्रसालादुत्तरत्र सीससालप्रकीर्तितः समुच्छ्राय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिका मध्ये सालयोस्तु द्वयोनृप दशयोजनगन्धस्तु प्रसूनानां समन्ततः हिरण्याभानि कुसुमान्युत्फुल्लानि निरन्तरम् अमृतद्रवसंयुक्तफलानि मधुराणि च ग्रीष्मर्तुर्नायकस्तस्या वाटिकाया नृपोत्तम शुक्रश्रीश्च शुचिष्टिश्च द्वे भार्ये जनसम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारशोभितो राजन् शीतलाम्बुनिषेविभिः सीससालादुत्तरत्राप्यारकूटमयः शुभः प्राकारो वर्तते राजन्मुनियोजनदैर्घ्यवान् हरिचन्दनवृक्षाणां वाटी मध्ये तयोः स्मृता सालयोरधिनाथस्तु वर्षर्तुर्मेघवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवचस्मृतः वज्रनिर्घोषमुखरश्चेन्द्रधन्वासमन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणाग्रतः नभश्रीश्च नभस्य श्रीस्वरस्यारस्य मालिनी अम्बादुलानि रत्निश्च भ्रमन्ती मेघयन्तिका वर्षयन्ती चिपुणिका वारिधारा च सम्मताः वर्षत्तोर्द्वादशप्रोक्ताः शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्धराखिला नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्बूनि रागिचित्तसमानि च वसन्ति देवाः सिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च ये देव्यर्थे समर्पिताः ते गणानि वसन्त्यत्र सविलासाश्च साङ्गनाः अरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोकात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्ण नानापल्लवशोभिता अधिष्ठातात्र सम्प्रोक्तः शरदृतुर्नामयः इशलक्ष्मीरुज्जलक्ष्मी द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गनाः सपरिच्छदाः पञ्चलोकमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महीशृङ्गैर्वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणान् सर्वाण्ये देवी कर्मकारिणः तत्राधिनाथः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगणः सायुधः सर्वान् रागिणो रञ्जयन् नृप सहस्रीश्च सहस्यष्टी द्वे भार्ये तस्य सम्मते
वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णः सालसम्प्रोक्तः सप्तहाटककल्पितः मध्ये कदम्बवाटीतु पुष्पपल्लवशोभिता कदम्बमदिराधाराः प्रवर्तन्ते सहस्रशः याभिर्निप्पीतपीताभिर्निजानन्दोऽनुभूयते तत्राधिनाथः सम्प्रोक्तः शैशिरर्तुर्महोदयः तपश्रीश्च तपश्च श्रीद्वे भार्ये तस्य सम्मते मोदमानः सहैताभ्यां वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्नमहानन्दसमन्विताः साङ्गनाः परिवारैस्तु सङ्घर्षः परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालः कुङ्कुमारुणविग्रहः पुष्परागमये भूमिर्वनान्युपवनानि च रत्नवृक्षालवालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिता द्रुमाः वनभूपक्षिणश्चैव रत्नवर्णजलानि च मण्डपा मण्डपस्तम्भा स्तरांसि कमलानि च प्राकारे तत्र यद्यथा तत्सर्वं तत्समं भवेत् परिभाषेयमुत्थिष्ठा रत्नसालाधिषु प्रभो तेजसास्याल्लक्षगुणपूर्वसालात् परो नृप दिक्पालानि वसंत्यत्र प्रतिब्रह्माण्डवर्तिनां दिक्पालानां समश्चात्मरूपा स्फूर्जद्वरायुधाः पूर्वसालं समुत्तुङ्गशृङ्गापूरमरावती नानोपवनसंयुक्ता महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात्ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तप्रतापवान् देवसेना परिवृतो राजतेत्रस्य तक्रतुः देवाङ्गनागणयुता शची तत्र विराजते वह्निकोणे वह्निपुरी वह्निपूसदृशी नृप स्वाकास्वथा समायुक्ता वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः यां याशायां यमपुरी तत्र दण्डधरो महान् स्वभटैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो भास्वत्तनयोऽस्ति यमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसैः परिवारितः खड्गधारी स्फुरन्नास्ते निर्वृतिर्निजशक्तियुक् वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महाध्यशसमारूढो वारुणी मधुविह्वलाः निजशक्तिसमायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्ध योगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिप यक्षाधिराजस्तत्रास्ते वृद्धिरुद्ध्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्दिलोधननायकः मणिभद्रपूर्णभद्रो मणिमान्मणिकन्धरः मणिभूषो मणिश्चग्वी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियुक् ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोऽधिदैवतम् मन्युमान् दीप्तनयनो बद्धपृष्ठमकेषुधिः स्फूर्जद्धनुर्वामहस्तोऽधिज्यधन्वभिरावृतः ससमानैरसङ्ख्यातरुद्रैः शूलवरायुधैः विकृताश्चैकरालाश्चैर्भवद्वह्निभिराश्चतः दशहस्तैः शतकरैः सहस्रभुजसंयुतैः दशपादैः दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचरा ये च भूमिचराः स्मृताः रुद्राध्याये स्मृता रुद्रास्तैः सर्वैश्च समावृतः
रुद्राणी कोटिसहितो भद्रकाళ్यादिमातृभिः नानाशक्तिसमाविष्टडामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन् विराजते मुण्डमालाधरो नागवलयो नागकन्धरः व्याघ्रचर्मपरीधानो गजचर्मोत्तरीयकः चिताभस्मानुलिप्ताङ्गप्रमथादिगणावृतः निनदण्डमरुद्वानैर्बधिरीकृतदिङ्मुखः हट्टघासः स्फोटशब्दैः सन्त्रासितनभस्थलः भूतसङ्घसमाविष्टो भूतावासे महेश्वरः ईशानदिक्पतिः सोऽयं नाम्ना चेशान एव च इति श्रीदेवी भागवते महापुराणे द्वादशस्कन्धे दशमोऽध्यायः। अथ एकादशोऽध्यायः। व्यास उवाच पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनवान् दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाश्चतसो नृप मध्ये भुवि समासीना चतुष्षष्टिमिताः कलाः नानायुधतरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु तत्तल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिवार्यस्थिताः सदा स्वस्वलोकजनेजुष्टाः स्वस्ववाहनकेतिभिः तासां नामानि वक्ष्यामि शृणुत्वं जनमेजय पिङ्गलाक्षी विशालाक्षी संवृद्धिर्वृद्धिरेव च श्रद्धा स्वाहा स्वधाभिख्या माया संज्ञा वसुन्धरा त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला चामला तद्वदरुणी पुनरारुणी प्रकृतिर्विकृतिसृष्टिस्थितिसंहृतिरेव च सन्ध्या माता सती हंसी मर्तिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यान्यासुरासुरविमर्दिनी लम्बोष्टी चोर्ध्वकेशी च बहुशीर्षा वृकोदरी रथरेखा क्वया पश्चात् शशिरेखा तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपालास्यात् तत्पश्चान्मदनातुरा अनङ्गानङ्गमथना तथैवानङ्गमेखला अनङ्गकुसुमा पश्चात् विश्वरूपासुरादिका क्षयङ्करी भवेच्छक्तिरक्षोभ्या च ततः परम् सत्यवादिन्यथ प्रोक्ता बहुरूपा शुचिव्रता उदाराख्या च वागीशी चतुष्षष्टिमिता स्मृताः जलज्विह्वावना सर्वा वमन्तो वह्निमुल्बणम् जलं पिबामः सकलं संकरामो विभावसुं पवनं स्तम्भयामोऽद्य भक्षयामोऽखिलं जगत् इति वाचं सङ्गिरन्ते क्रोधसंरक्तलोचनाः चापबाणधरा सर्वा युद्धायैवोत्सुकाः सदा दंष्टाकटकटारावैर्बधिरीकृतदिङ्मुखा पिङ्गोर्ध्वकेश्च सम्प्रोक्ताश्चापबाणकराः सदा शताक्षौकिणिकासेनाप्येकैकस्याः प्रकीर्तिता एकैकशक्तेः सामर्थ्यं लक्षब्रह्माण्डनाशने शताक्षौकिणिकासेना तादृशी नृपसत्तमा किं न कुर्या जगत्यस्मिन्न शक्यं वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् साले स्थिता मुने रथानां गणना नास्ति हयानां करिणां तथा शस्त्राणां गणना तद्वद्गणानां गणना तथा पद्मरागमयादग्रे गोमेदमणिनिर्मितः दशयोजनदैर्घ्येण प्राकारो वर्तते महान् भास्वज्जपाप्रसूनाभो मध्यभूस्तस्य तादृशी गोमेदकल्पितान्येव तद्वासि सदनानि च पक्षिणस्तम्भवर्याश्च वृक्षा व्याप्य सरांसि च गोमेदकल्पिता एव कुङ्कुमारुणविग्रहः तन्मध्यस्था महादेव्यो द्वात्रिंशच्चक्तयः स्मृताः नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः
प्रत्येकलोकवासिन्यः परिवार्य समं ततः गोमेधसाले सन्नद्धाः पिशाचवदना नृप स्वर्लोकवासिभिर्नित्यं पूजिताश्च कबाकवः क्रोधरक्तेक्षणाबिन्धि वचच्छिन्दितकेति च वदन्ति सततं वादं युद्धोत्सुककृतं तराः एकैकस्या महाशक्ते दशाक्षौकिणिकामता सेना तत्राप्येकशक्तिर्लक्षब्रह्माण्डनाशिनी तादृशीनां महासेना वर्णनीया कथं नृप रथानां नैव गणना वाहनानां तथैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजते तासां नामानि वक्ष्यामि पापनाशकराणि च विद्याक्रीपुष्टयप्रज्ञासिनी वाली कुहुस्तथा रुद्रा वीर्या प्रभानन्दा पोषिणी रुद्धिदा शुभा कालरात्रिर्महारात्रिर्भद्रकाली कपर्दिनी विकृतिर्दण्डिमुण्डिन्यौ सेन्दुखण्डासिखण्डिनी निशुम्भशुम्भमथिनी महिषासुरमर्दिनी इन्द्राणी चैव रुद्राणी शङ्करार्थशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपिपालिनी अम्बिकाक्लादिनी पश्चादित्येवं शक्तयः स्मृता यद्येताः कुपिता देव्यस्तदा ब्रह्माण्डनाशनं पराजयो न चैतासां कदाचित्पतितस्तिः गोमेदकमयादग्रे सद्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्खलाबद्धो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूव्यापि सर्वं हीरमयं स्मृतं गृहाणि वीथयोरथ्या महामार्गाङ्गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशाः दीर्घिकाश्रेणयो व्याप्यस्तडागाः कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैका लक्षदासीभिः सेविता मदगर्विताः तालवृन्धधराः काश्चिच्छषकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योऽतिगर्विताः काश्चिच्छत्रधारिण्यश्चामराणां वितारिकाः नानावस्त्रधराः काश्चित् पुष्पकराम्बुजाः नानादर्शकराः काश्चित् कुङ्कुमलेपनं धारयन्त्यकज्जलं च सिन्दूरं चषकं काश्चिच्चित्रकनिर्मात्य पादसंवाहने रताः काश्चित्तु भूषाकारिण्यो नानाभूषाधराः पराः पुष्पभूषणनिर्मात्य पुष्पशृङ्गारकारिकाः नानाविलासचतुरा भक्त्य एवं विधाः पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपाले सवशातुच्छीकृतजगत्त्रयाः एतादूत्यस्नुता देव्यशृङ्गारमदगर्विताः तासां नामानि वक्ष्यामि शृणु मे नृपसत्तम अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततो प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगाश्च तथा भुवनपालिका स्यात् सर्वशिशिरानङ्गवदनानङ्गमेखला विद्युद्धामसमानाङ्गत्पणत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशला सर्वकार्येषु वेत्रहस्ता समन्ततः अष्टदिक्षु तथैतासां प्राकारार्बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः गोमेदकमयादग्रे सद्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्खलाबद्धो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूव्यापि सर्वं हीरमयं स्मृतं गृहाणि वीथयोरथ्या महामार्गाङ्गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशाः
दीर्घिकाष्टेन यो व्याप्यस्तडागाः कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैका लक्षदासीभिः सेविता मदगर्विताः तालवृन्दधराः काश्चिच्छषकाढ्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योऽतिगर्विताः काश्चिच्छत्रधारिण्यश्चामराणां वितारिकाः नानावष्टधराः काश्चित् पुष्पकराम्बुजाः नानादर्शकराः काश्चित् कुङ्कुमलेपनं धारयन्त्यकज्जलं च सिन्दूरं चषकं पराः काश्चिच्चित्रकनिर्मात्य पादसंवाहने रताः काश्चित्तु भूषाकारिण्यो नानाभूषाधराः पराः पुष्पभूषणनिर्मात्य पुष्पशृङ्गारकारिकाः नानाविलासचतुरा भक्त्य एवं विधाः पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपाले सवशातुच्छीकृतजगत्त्रयाः एतादूत्यस्नुता देव्यशृङ्गारमदगर्विताः तासां नामानि वक्ष्यामि शृणु मे नृपसत्तम अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततो प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगास्यात् तथा भुवनपालिका स्यात् सर्वशिशिरानङ्गवदनानङ्गमेखला विद्युद्दामसमानाङ्गत्पणत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशला सर्वकार्येषु वेत्रहस्ता समन्ततः अष्टदिक्षु तथैतासां प्राकारार्बहिरेव च सदनानि विराजन्ते नानावाहनकेतिभिः वज्रशालादग्रभागे सालो वैडूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैडूर्यभूमिः सर्वापि गृहाणि विविधानि च वीथ्योरध्या महामार्गाः सर्वे वैडूर्यनिर्मिताः वापीकूपतडागाश्च स्रवन्तीनां तटानि च वालुगा चैव सर्वापि वैडूर्यमणिनिर्मिता तत्राष्टदिक्षु परितो ब्राह्म्यादीनां च मण्डलम् निजैर्गुणैः परिवृतं भ्राजते नृपसत्तम प्रतिब्रह्माण्डमातॄणां ताः समष्टयैरिताः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणी चामुण्डा सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मा रुद्रादिदेवानां समाकारास्तु तास्नुताः जगत्कल्याणकारिण्यः स्वस्वसेना समावृताः तत्सालश्च चतुर्द्वार्षु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालङ्काराणि नित्यशः दन्तिनः कोटिशो वाहाः कोटिशशिबिकास्तथा हंसाः सिंहाश्च गरुडा मयूरा वृषभास्तथा तैर्युक्ताः स्कन्दनास्तद्वत् कोटिशो नृपनन्दन पार्ष्णिग्राहसमायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैडूर्यमणिसालस्य व्यग्रे सालपरस्मृतः दशयोजनतुङ्गोऽसाविन्द्रनीलाश्मनिर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापीकूपतडागाश्च सर्वे तन्मणिनिर्मिताः तत्र पद्मं तु सम्प्रोक्तं बहुयोजनविस्तृतं षोडशारं दीप्यमानं तु सुदर्शनमिवापरं तत्र षोडशशक्तीनां स्थानानि विविधानि च सर्वोपस्करयुक्तानि संवृद्धानि वसन्ति तासां नामानि वक्ष्यामि शृणु मे नृपसत्तम कराळी विकराळी च ततो मा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मी स्तुतिश्चैव स्मृतिधृतिः
श्रद्धा मेधामतिः कान्तिरार्या षोडशशक्तयः नीलजीमूतसङ्कासा करवालकराम्बुजाः समाखेटकधारिण्यो युद्धोपक्रान्तमानसाः सेनान्यः सकलागेताः श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानां शक्तीनां नायिका स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी सिद्ध्युपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विताः एतत्पराक्रमं वक्तुं सहस्रास्योऽपि न क्षमः इन्द्रनीलमहासालादग्रे तु बहुविस्तृतः मुक्ताप्राकार उदितो दशयोजनदैर्घ्यवान् मध्यभूपूर्ववत् प्रोक्ता तन्मध्येष्टदलाम्बुजं मुक्तामणिगणाकीर्णं विस्तृतं तु सकेसरं तत्र देवी समाकारा देव्यायुधधराः सदा सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इंगितज्ञास्तु पण्डिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्यभिप्रायबोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनां प्राणिनां ताः समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तशृणुनुपोत्तम अनङ्गकुसुमा प्रोक्ताप्यनङ्गकुसुमातुरा अनङ्गमदना तद्वदनङ्गमदनातुरा भुवनपाला तु सा गगनवेगा चैव ततः परं शशिरेखा च गगनरेखा चैव ततः परं पाशाङ्कुशवरा भीतिधरा अरुणविग्रहाः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणम् मुक्तासालादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णं कोणस्था देवता शृणु पूर्वकोणे चतुर्वक्त्रो गायत्रीसहितो विधिः कुण्डिकाक्षगुणाभीतिदण्डायुधधरः परः तदायुधधरा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तशास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्ति ये ब्रह्मविग्रहाः सन्ति गायत्री विग्रहाश्च ये व्याकृतीनां विग्रहाश्च ते नित्यं तत्र सन्ति रक्षकोणे शङ्खचक्रगदाम्बुजकराम्बुजाः सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहाः सन्ति मत्स्यकूर्मादयोऽखिलाः सावित्री विग्रहा ये च ते सर्वे तत्र वसन्ति वायुकोणे परस्वक्षमालाभयवरान्वितः महारुद्रो वर्ततेऽत्र सरस्वत्यपि तादृशी ये ये तु रुद्रभेदास्युर्दक्षिणास्यादयो नृप गौरीभेदाश्च ये सर्वे ते तत्र निवसन्ति चतुष्षष्ट्यागमागे च ये चान्येऽप्यागमाः स्मृताः ते सर्वे मूर्तिमन्तश्च तत्र वै निवसन्ति अग्निकोणे रत्नकुम्भं तथा मणिकरण्डकं दधानो निजहस्ताभ्यां कुबेरो धननायकः नानावीथिसमायुक्तो महालक्ष्मीसमन्वितः देव्या निधिपतिस्वास्ते स्वगुणैः परिवेष्टितः वारुणे तु महाकोणे मदनो रतिसंयुतः पाशाङ्कुशधनुर्बाणधरो नित्यं विराजते शृङ्गारमूर्तिमन्तस्तु तत्र सन्निहिताः सदा ईशानकोणे विघ्नेशो नित्यं पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नाकर्ता विराजते विभूतयो गणेशस्य या सन्ति रूपोत्तम ता सर्वाणि वसन्त्यत्र महैश्वर्यसमन्विताः प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः एते ब्रह्मादयः प्रोक्ताः सेवन्ते जगदीश्वरम् महामारक तस्याग्रे शतयोजनदैर्घ्यवान्
प्रवालसालोऽस्यपरः कुङ्कुमारुणविग्रहः मध्यभोस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगना रक्ता चतुर्थी तु कराळिका महोच्छुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालसालादग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिप तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येव तडागाश्च सरांसि च श्रीदेव्या एव ताराश्चुते तत्र निवसन्ति महाविद्या महाभेदा सन्ति तत्रैव भूमिप निजावरणदेवीभिर्निजभूषणवाहनैः सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवता सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहं महत् तत्रत्यं वस्तुमात्रं तु चिन्तामणिविनिर्मितं सूर्योद्गारोपरैस्तद्वश्चन्द्रोद्गारोपलैस्तथा विद्युत्प्रभोपलैस्तम्भा कल्पितास्तु सकष्टशः येषां प्रभाभिरन्तस्थं वस्तु किञ्चिन्न दृश्यते। इति श्रीदेवी भागवते महापुराणे द्वादशस्कन्धे एकादशोऽध्यायः। अथ द्वादशोऽध्यायः। व्यास उवाच तदेव देवी सदनं मध्यभागे विराजते सकष्टस्तम्भसंयुक्ताश्चत्वारस्तेषु मण्डपाः शृङ्गारमण्डपश्चैको मुक्तिमण्डप एव च ज्ञानमण्डपसंज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्डपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाकान्त्या भ्राजन्ते मण्डपाः शुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता मल्लिका कुन्दवनिका यत्र पुष्पलताः स्थिताः असङ्ख्याता मृगमदैः पूरितास्तस्रवा नृप महापद्माटवी तद्वद् रत्नसोपाननिर्मिता सुधारसेन सम्पूर्णा गुञ्जन्मत्तमधुव्रता हंसकारण्डवाकीर्णा गन्धपूरितदिक्तटा वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितं शृङ्गारमण्डपे देव्यो गायन्ति विविधैः स्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्डपमध्ये तु मोचयत्यनिशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थे मण्डपे चैव जगद्रक्षाविचिन्तनं मन्त्रिणी सहिता नित्यं करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः परैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते पञ्चखुरा प्रोक्ता फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्थं द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायं तदर्थाङ्गो महेश्वरः कन्दर्पदर्पणासोद्यत्कोटिकन्दर्पसुन्दरः पञ्चवक्त्रः त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीतिपरशोन्वरं च निजबाहुभिः दधानः षोडशाब्दोऽसौ देव सर्वेश्वरो महान् कोटिसूर्यप्रतीकाशश्चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्काशस्त्रिनेत्रः शीतलद्युतिः वामाङ्के षण्णिषण्णास्य देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्णकाञ्चीदामविराजिता तप्तकाञ्चनसन्नद्धवैडूर्याङ्गदभूषणा कनच्छ्रीचक्रताटङ्कविटङ्कवदनाम्बुजा ललाटकान्तिविभव विजितार्थसुधाकरा बिम्बकान्तितिरस्कारी रदच्छदविराजिता लसत्कुङ्कुमकस्तूरी तिलकोद्भासितानना
दिव्यचूडामणिस्फारच्चञ्चन्द्रकसूर्यका उद्यत्कान्तिसमस्वच्छनासाभरणपासुरा चिन्ताकालम्बितस्वच्छमुक्ता गुच्छविराजिता पाटीरपङ्ककर्पूरकुङ्कुमालङ्कृतस्तनी विचित्रविविधा कल्पा कम्बुसङ्काशकन्धरा दाडिमीफलबीजाभदन्तपङ्क्तिविराजिता अनर्घ्यरत्नघटितमुकुटाञ्चितमस्तका मत्तालिमाला विलसदलकाढ्यमुखाम्बुजा कलङ्ककार्स्य निर्मुक्तशरच्चन्द्रनिभानना जाह्नवीसलिलावर्तशोभिनाभिविभूषिता माणिक्यशकलापर्थ मुद्रिकाङ्गुलिभूषिता पुण्डरीकदलाकारनयनत्रयसुन्दरी कल्पिताच्छमकारागपद्मरागोज्ज्वलप्रभा रत्नकिङ्किणिकायुक्तरत्नकङ्कणशोभिता मणिमुक्ता सरापारलसत्पदकसन्ततिः रत्नाङ्गुलिप्रविततप्रभाजाललसत्करा कञ्चुकी गुम्फितापार नानारत्नततिद्युतिः मल्लिकामोदथम्मिल्लमल्लिका विसरावृता सुवृत्तनिबिडोत्तुङ्गकुचभारालसा वरपासाङ्कुशाभीतिलसद्बाकुचतुष्टया सर्वशृङ्गारवेषाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यधारा सर्वस्वा निर्व्याजकरुणामयी निजसंलापमाधुर्यविनिर्भर्सितकच्छपी कोटिकोटिरवीन्दूनां कान्तिं व्यापिप्रतीपरा नानासखीभिर्दासीभिस्तथा देवाङ्गनादिभिः सर्वाभिर्देवताभिस्तु समन्तात्परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जा तुष्टिस्तथा पुष्टिः कीर्तिः कान्तिः क्षमादया बुद्धिर्मेधा स्मृतिर्लक्ष्मी मूर्तिमन्त्योऽङ्गना स्मृताः जया च विजया चैवाप्सिता चापराजिता नित्या विलासिनी दोग्ध्री त्वघोरा मङ्गलानवा पीठशक्तयेतास्तु सेवन्ते यां पराम्बिकं यस्यास्तु पार्श्वभागेस्तो निधीतो शङ्खपद्मको नवरत्नमहानद्यस्तथा वैकाञ्चनष्टवाः सप्तधातुवः नद्यो निधिभ्यान्तु विनिर्गताः सुधास्विन्ध्यन्तगामिन्यस्ता सर्वानुपसत्तम सा देवी भुवनेशानी तद्वामाङ्के विराजते सर्वेशत्वं महेशस्य यत्सङ्गादेव नान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणुभूमिव सहस्रयोजनायामं महान्तस्तत्प्रचक्षते तदुत्तरे महाशाला पूर्वस्माद्विगुणा स्मृताः अन्तरिक्षगतन्त्वे तन्निराधारं विराजते संकोचस्य विकासस्य जायतेस्य निरन्तरं पटवत्कार्यवशतः प्रलये सर्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासका सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिप देवी क्षेत्रे योजयन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सव घृतकुल्या दुग्धकुल्या दधिकुल्या मधुष्टवाः स्यन्द्यन्ति सरितः सर्वास्तथामृतवः पराः द्राक्षारसवः काश्चिज्जम्बूरसवः पराः आम्रेक्षुरसवाहिन्यो नद्यस्तास्तु सकष्टशक मनोरथफला वृक्षा व्याप्य कूपास्तथैव च यथेष्टपानफलदा नन्यूनं किञ्चिदस्ति न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानः षष्ठीका सहस्रादित्यवर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्ना केचित् सामीप्यताङ्गताः स्वरूपता गता केचित् साक्षितां च परे गताः
यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनाम् समष्टयस्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटिमहामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकला साम्यावस्थात्मिकां शिवां कारणब्रह्मरूपां तां मायाशबलविग्रहाम् इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचन्द्रौ नो विद्युत्कोटयोऽग्निस्तथैव च एतस्य भासा कोट्यं स कोट्यं सेनापि ते समाः क्वचिद्विद्रुमसङ्कासं क्वचिन्मरकतच्छवि विद्युत्भानुसमच्छायं मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततं क्वचित् क्वचित् सिन्दूरनीलेन्द्रं माणिक्यसदृशच्छवि हीरसारमहागर्भद्धगद्धगितदिक्तटं कान्त्यादावानलसमं तप्तकाञ्चनसन्निभं क्वचिच्चन्द्रोबलोद्गारं सूर्योद्गारं च कुत्रचित् रत्नशृङ्गसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रैरत्नफलैर्वृक्षैश्च परिमण्डितं न्युत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलं कोकिलाकाकलीलापैः सुकलापैश्च शोभितं सुरम्यरमणीयाम्बुलक्षावतिसरोवृतं तन्मध्यभागविलसद्विकचित्ररत्नपङ्कजैः सुगन्धिभिः समन्तात् वासितं शतयोजनं मन्दमारुतसम्भिन्नशलद्रुमसमाकुलं चिन्तामणिसमूहानां ज्योतिषावितताम्बरं रत्नप्रभाभिरभितो दगत्थकितदिक्तटं वृक्षव्रातमहागन्धवातव्रातसुपूरितं धूपधूपायितं राजन्मणिद्वीपायुतोज्ज्वलं मणिजालकसच्चिद्रतररोदरकान्तिभिः दिङ्मोहजनकं चैतद्धर्पणोदरसंयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञताया सर्वायास्तेजसस्याखिलस्य च पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलाया दयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे ते दैवान्तर्भवन्ति इति ते वर्णितं राजन्मणिद्वीपं महत्तरं महादेव्याः परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वपापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकं त्वेतत् पठेन्नित्यं समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्न हि नवीनगृहनिर्माणे वास्तुयागे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते इति श्रीदेवी भागवते महापुराणे 12 स्कन्धे 12 अध्यायः।